त्रिदलं त्रिगुणाकारं त्रिनेत्र च त्रिधायुतं त्रिजन्म पापसंहारं मेकबिल्वं शिवार्पणं त्रिशाखैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैस्तथा शिवपूजां करिष्यामि एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजितं नन्दिकेश्वरं शुध्यते सर्वपापेभ्यः एकबिल्वं शिवार्पणं शालिग्रामशिलामेकां विप्राणां जातु अर्पयेत् सोमयज्ञमहादानमेकबिल्वं शिवार्पणं दन्तिकोटिसहस्राणि अश्वमेधशतानि च कोटिकन्या महादानं मेकबिल्वं शिवार्पणं लक्ष्म्याश्च स्तन उत्पन्नं महादेव सदा प्रियं बिल्ववृक्षं प्रयच्छामि एकबिल्वं शिवार्पणं दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारं मेकबिल्वं शिवार्पणं मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणो अग्रतः शिवरूपाय एकबिल्वं शिवार्पणं बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्तः शिवलोकं वाप्नुयात्। त्रिदलं त्रिगुणाकारं त्रिनेत्र च त्रिधायुतं त्रिजन्म पापसंहारं मेकबिल्वं शिवार्पणं त्रिशाखैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैस्तथा शिवपूजां करिष्यामि एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजितं नन्दिकेश्वरं शुध्यते सर्वपापेभ्यः एकबिल्वं शिवार्पणं शालिग्रामशिलामेकां विप्राणां जातु अर्पयेत् सोमयज्ञमहादानमेकबिल्वं शिवार्पणं दन्तिकोटिसहस्राणि अश्वमेधशतानि च कोटिकन्या महादानं मेकबिल्वं शिवार्पणं लक्ष्म्याश्च स्तन उत्पन्नं महादेव सदा प्रियं बिल्ववृक्षं प्रयच्छामि एकबिल्वं शिवार्पणं दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारं मेकबिल्वं शिवार्पणं मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणो अग्रतः शिवरूपाय एकबिल्वं शिवार्पणं बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्तः शिवलोकं वाप्नुयात्। त्रिदलं त्रिगुणाकारं त्रिनेत्र च त्रिधायुतं त्रिजन्म पापसंहारं मेकबिल्वं शिवार्पणं त्रिशाखैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैस्तथा शिवपूजां करिष्यामि एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजितं नन्दिकेश्वरं शुध्यते सर्वपापेभ्यः एकबिल्वं शिवार्पणं शालिग्रामशिलामेकां विप्राणां जातु अर्पयेत् सोमयज्ञमहादान
मेकबिल्वं शिवार्पणम् दन्तिकोटिसहस्राणि अश्वमेधशतानि च कोटिकन्या महादानं मेकबिल्वं शिवार्पणम् लक्ष्म्याश्च स्तन उत्पन्नं महादेव सदा प्रियं बिल्ववृक्षं प्रयच्छामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् मेकबिल्वं शिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणो अग्रतः शिवरूपाय एकबिल्वं शिवार्पणम् बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्तः शिवलोकं वाप्नुयात्। त्रिदलं त्रिगुणाकारं त्रिनेत्र च त्रिधायुतं त्रिजन्म पापसंहारं मेकबिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैस्तथा शिवपूजां करिष्यामि एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजितं नन्दिकेश्वरं शुध्यते सर्वपापेभ्यः एकबिल्वं शिवार्पणम् शालिग्रामशिलामेकां विप्राणां जातु अर्पयेत् सोमयज्ञमहादान मेकबिल्वं शिवार्पणम् दन्तिकोटिसहस्राणि अश्वमेधशतानि च कोटिकन्या महादानं मेकबिल्वं शिवार्पणम् लक्ष्म्याश्च स्तन उत्पन्नं महादेव सदा प्रियं बिल्ववृक्षं प्रयच्छामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् मेकबिल्वं शिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणो अग्रतः शिवरूपाय एकबिल्वं शिवार्पणम् बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्तः शिवलोकं वाप्नुयात्। त्रिदलं त्रिगुणाकारं त्रिनेत्र च त्रिधायुतं त्रिजन्म पापसंहारं मेकबिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैस्तथा शिवपूजां करिष्यामि एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजितं नन्दिकेश्वरं शुध्यते सर्वपापेभ्यः एकबिल्वं शिवार्पणम् शालिग्रामशिलामेकां विप्राणां जातु अर्पयेत् सोमयज्ञमहादान मेकबिल्वं शिवार्पणम् दन्तिकोटिसहस्राणि अश्वमेधशतानि च कोटिकन्या महादानं मेकबिल्वं शिवार्पणम् लक्ष्म्याश्च स्तन उत्पन्नं महादेव सदा प्रियं बिल्ववृक्षं प्रयच्छामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् मेकबिल्वं शिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणो
अग्रतः शिवरूपाय एकबिल्वं शिवार्पणम् बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपाप विनिर्मुक्तः शिवलोकं वाप्नुयात्।